सर्वेभ्यः नमस्कारः। शुद्धिकौमुदी कक्षां प्रति सर्वेषां हार्दं स्वागतम्। पूर्वतनकक्षायां सुबन्ताः इति विषये कांश्चन सुबन्तान् वयं दृष्टवन्तः। तेनैव क्रमेण अग्रे गच्छामः। पूर्वतनकक्षायां पाठितानां विषयाणां विषये कस्यापि सन्देहः अस्ति चेत् कृपया प्रष्टुमर्हन्ति। यदि सन्देहः अस्ति कृपया हस्तम् उत्तोलयन्तु, अन्यथा अग्रे गच्छामः। अत्र कश्चन शब्दः अस्ति, अधीनस्थाभ्यः संस्थाभ्यः तेन पत्रं प्रेषितम्। अधीनस्थाभ्यः इति प्रयोगः अस्थाने, अधीनाभ्यः इति प्रयोक्तव्यम्। अधीनः नाम अस्वतन्त्रः, आश्रितः वा। अधीनाः संस्थाः इति प्रयोगेण एव इष्टसिद्धिः। गृहस्थः इत्यादौ यथा गृहे तिष्ठति इति गृहस्थः इति विग्रहः, अत्र तत्र चेत् गृहस्थः इत्यत्र गृहशब्दस्य अधिकरणता आसीत्। गृहेषु तिष्ठति इति गृहस्थः। अत्र अधीनशब्दस्य तथा अधिकरणता नास्ति। यदि अधिकरणता स्यात् अधीनस्थः, अधीने तिष्ठति इत्यादि वक्तुं शक्येत। अत्र तु तादृशः अर्थः नास्ति इत्यतः अधीनाभ्यः संस्थाभ्यः इत्येव वक्तव्यम्। चातकपक्षिरपि मेघं न याचते इति प्रयोगः। सः चातकपक्षिः इति अपशब्दः। चातकपक्षी इति प्रयोक्तव्यम्। पक्षौ अस्य स्तः इति पक्षी। अत्र पक्षी इत्यत्र इनि प्रत्ययः। आता इनि ठनौ इति पाणिनीयं सूत्रम्। पञ्चमे अध्याये द्वितीये पादे अत्र कश्चन दोषः अस्ति। द्वितीयम् इति भवेत्। पञ्चम अध्याये द्वितीयपादे पञ्चदशोत्तरशततमं सूत्रम्। अतः इनि ठनौ इति तेन सूत्रेण पक्ष इनि प्रत्ययः भवति। पक्षिन् इति शब्दः इनि प्रत्ययान्तत्वात् सः शब्दः नकारान्तः, इन्नन्तः, न तु इकारान्तः। इन्नन्तस्य प्रथमा एकवचनान्ते ईकारस्य श्रवणं भवति, यथा पक्षी इत्यत्र पक्षी इति रूपम्। अत्र इकारस्य ह्रस्वत्वं विसर्गश्रवणं वा नास्ति। पक्षिः इति ह्रस्वः वा विसर्गः वा नास्ति। अतः पक्षिः इति प्रयोगः अज्ञानमूलकः एव। अतः चातकपक्षी इति प्रयोक्तव्यम्। पक्षिशब्दः इनि प्रत्ययान्तः इति स्मरणीयम्। कार्यस्य सफलतायै विशेषप्रयत्नः करणीयः। अत्र तस्मात् पूर्वम् अन्यः विषयः स्वीकृतः। अत्र न कापि विशेषता। विशेषता इति प्रयोगः न दोषाय। विशेषशब्दः धर्मिपरः अस्ति इति अग्रे वयं पश्यामः। अग्रे पूर्वमिति अस्ति, सः विषयः अग्रे उच्यते अस्मिन् पाठे। विशेषस्य भावः विशेषता। भावार्थे तस्य भावस्त्वतलौ इति सूत्रेण तल् इति प्रत्ययः। विशेषता इति तल् इति प्रत्ययः। तलन्तं स्त्रियाम् इति कश्चन नियमः, व्याकरणस्य लिङ्गानुशासनस्य नियमः। अतः विशेषता इति रूपम्।
कार्यस्य सफलतायै विशेषप्रयत्नः करणीयः। विशेषप्रयत्नः इति प्रयोगः न दोषाय। प्रयत्नविशेषः इत्यपि प्रयोगः कर्तुं शक्यः। विशेषप्रयत्नः इत्यत्र प्रयत्नः विशेष्यम्। विशेषः इति विशेषणम्। किन्तु विशेषपदं तु धर्मबोधकम्, अतः तत् विशेषणं भवितुं नार्हति। विशेषेण युक्तः भवति विशिष्टः, सः धर्मिबोधकः। अतः विशिष्टः प्रयत्नः इत्येव प्रयोगः साधुः इति केचन वदन्ति, किन्तु तत् असत्। विशेषपदं पुल्लिङ्गवाचि धर्मपरमेव इति तु सत्यं। धर्मिपरत्वम् वैशिष्ट्यादयः अर्थाः तस्य सन्ति, किन्तु धर्मपरत्वमात्रम् इति तस्य अर्थः नास्ति। धर्मिपरत्वम् अपि अस्ति तस्य। एतद्विषये कालिदासप्रयोगः यथा शशामवृष्ट्या विनादवाग्निः आसीद्विशेषा फलपुष्पवृद्धिः रघुवंशः। अत्र विशेषशब्दः धर्मिपरत्वेनैव प्रयुक्तः इति स्पष्टम्। तस्मात् विशेषशब्दः धर्मिपरं प्रयोगम् अर्हति इति सिद्धम्। अतः एव लोके विशेषप्रयत्नः, विशेषवार्ता, विशेषकार्यक्रमः इत्यादयः प्रयोगाः क्रियमाणाः दृश्यन्ते। अतः विशेषप्रयत्नः इति प्रयोगः न दोषाय, प्रयत्नविशेषः इत्यपि वक्तुं शक्यते। विशेषता इति विषये वयं पूर्वमत्र दृष्टवन्तः। विशेषता इति प्रयोगः अपि न दोषाय। तत्र विशेषता इत्यत्र तस्य भावस्तुतलौ इति सूत्रेण तल् प्रत्ययः, तलन्तं स्त्रिया विशेषता इति रूपम्। एतत् कार्यं नितरां कष्टकरम्। कष्टं कार्यं मया कृतम्। भवतः गमनं मम कष्टाय कल्पेत इति अत्र त्रीणि वाक्यानि सन्ति। त्रिषु अपि वाक्येषु कष्टशब्दः प्रयुक्तः। प्रथमे वाक्ये कष्टशब्दः धर्मपरः, कष्टं करोति इति कष्टकरः। द्वितीये वाक्ये कष्टशब्दः कार्यस्य विशेषणं, कष्टं कार्यम्। तस्मात् तद् धर्मिपरं, धर्मी एव विशेषणं भवति। तृतीये वाक्ये कष्टशब्दः धर्मपरः। एवं तर्हि कष्टशब्दः धर्मिपरः उत धर्मपरः? कष्टं कार्यमिति प्रयोगः भवितुमर्हति, त कष्टकरं कार्यम् इत्येव प्रयोगः इति प्रश्नः चेत् उभयतापि प्रयोगः साधुः। कष्टशब्दस्य धर्मपरत्वे न कस्यापि विप्रतिपत्तिः। धर्मिपरत्वम् अस्ति किम् इति बहूनां सन्देहः। धर्मिपरत्वम् अपि अस्ति। प्राचीनप्रयोगान् वयं पश्यामः। मनुस्मृतौ बन्धनानि च कष्टानि परप्रेष्यत्वमेव च, कष्टमाहुररिम्बुधाः इत्यपि तत्रैव मनुस्मृतौ। अमरकोशोऽपि वदति स्यात् कष्टं पृच्छमाभीलं त्रिष्वेषां भेदगामी यत्। कष्टादिषु शब्देषु यत् द्रव्यगामी धर्मिपरं तत् त्रिषु लिङ्गेषु अपि भवति इति तस्य तात्पर्यम्। तस्मात् कष्टशब्दः धर्मिपरः अपि अस्ति। अतः कष्टकरं कार्यं, कष्टं कार्यम् इति उभयथा अपि प्रयोगः साधुः।
कष्टकरं कार्यम् इत्येवं प्रयोगः आधिक्येन लोके दृश्यते। त्रिष्वेषां भेदगामी यत् इति वदन् अमरटीकाकारः सुधाकारः दुःखासेव दुःखः सुतो निर्गतः सर्वं दुःखं विवेकिनः इति त्रीणि वाक्यानि उदाहरति। तस्मात् दुःखशब्दः धर्मीपरः अपि अस्ति इति ज्ञायते। तस्य धर्मपरत्वे कस्यापि सन्देहः नास्ति। सुसुखा न च दुःखा सा न शीता न च घर्मधा इति हरिवंशः। भेकाभः पीड्यते दुःखैः शोणितक्षयसम्भवैः इति भावप्रकाशः। दुःखैः रोगैः इति तस्य व्याख्यानम्। इति एतावत् वयं कष्टशब्दस्य विषये ज्ञातवन्तः। इदानीम् अत्र अर्धशब्दस्य विषये विचारः अस्ति। एतावता उक्तेषु कस्यापि सन्देहः अस्ति चेत् प्रष्टुमर्हन्ति, अन्यथा अग्रे गच्छामः। महादेवन महोदयस्य प्रश्नः अस्ति वा? अस्ति महोदय। कृपया पृच्छतु। चातकपक्षी इति शब्दे पक्षिशब्दः नकारान्तः नपुंसकलिङ्गः इति मन्ये। पक्षि पक्षिणी पक्षीणी इति अस्ति किल? अस्ति। चातकपक्षी इति शब्दस्य चातकः इति पक्षिशब्दस्य विशेषशब्दः, विशेषणशब्दः। तत्र चातकपक्षी इति शब्दस्य शब्दः चातकपक्षि चातकपक्षिणी चातकपक्षीणी इति भवति वा? परन्तु चातकपक्षी इति प्रयोक्तव्यम् इति दीर्घशब्द चातकपक्षी इति दीर्घशब्दः दत्तः। सत्यं। सः अपि तत्र पक्षिशब्दः यथापि तथा एव प्रवर्तते। तत्र प्रथमा विभक्ति कथं भवति? प्रथमा चातकपक्षी इत्येव। चातकपक्षी इत्येव। दीर्घः या दीर्घः? दीर्घः। सत्यम्। अर्धशब्दस्य विषये अग्रे वयं पश्यामः। तेन फलार्थः खादितः, तेन अर्धफलं खादितम् इति प्रयोगः अस्ति। अत्र स्थितम् उभयविधम् अपि वाक्यं शुद्धमेव। आदौ अर्धशब्दस्य स्वरूपम् अस्माभिः ज्ञातव्यम्। सः अर्धशब्दः द्विविधः, समांशवाची समांशवाची अंशसामान्यवाची च इति द्विधा। समे अंशे अर्धशब्दः नपुंसकलिङ्गः एव। अंशसामान्यवाची तु पुंसि नपुंसके वा। अत्र अमरकोशप्रामाण्यम् अस्माभिः द्रष्टव्यम्।
वापुंसि अर्धो अर्धं समेंशके इति अमरः। भाष्ये तु समविप्रभागे नपुंसकलिङ्गः अर्धशब्दः, अत्र कश्चन दोषः अस्ति, अर्ध इति भवेत्, अर्धशब्दः अंशसामान्यवाची तु पुल्लिङ्गः इति उक्तम्। यदा किमपि वस्तु छिद्यते, कर्त्यते, विदार्यते वा तदा तस्य भागद्वयं भवति। उभौ अपि भागो यदा समानाकारो भवतः तदा अर्धम् इति नपुंसकलिङ्गविशिष्टस्य प्रयोगः। यदा भागयोः समता नास्ति तदा अर्धः इति पुल्लिङ्गप्रयोगः। नपुंसकलिङ्गवाची अर्धशब्दः अर्धम् इति प्रथमा तत्पुरुषसमासं प्राप्नोति। अर्धं नपुंसकम् इति सूत्रम्। अर्धशब्दस्य पूर्वनिपातः प्रथमानिर्दिष्टं समास उपसर्जनं पूर्वम् इति। उपसर्जनसंज्ञा अस्ति इत्यतः तस्य पूर्वनिपातः, अतः अर्धफलम् इति प्रयोगः। अत्र अर्धशब्दः समांशवाची एव स्यात् इति स्मर्तव्यम्। यदि अर्धशब्दः समांशवाची न, तर्हि फलस्य अर्थः फलार्थः इति षष्ठे तत्पुरुषः। षष्ठे तत्पुरुषस्थले अर्थशब्दः अंशसामान्यवाची समांशवाची न, आहत्य एवम् उक्तं भवति। अर्थशब्दः द्विधा, समांशवाची अंशसामान्यवाची च। समांशवाची नपुंसके अर्धम् इति रूपं प्रथमा तत्पुरुषसमासं प्राप्नोति। अर्धं फलस्य अर्थफलम्। अंशसामान्यवाची शब्दः सः पुंसि अर्थः इति रूपं षष्ठी तत्पुरुषसमासं प्राप्नोति। फलार्थः, फलस्य अर्थः फलार्थः इति विवेकः। तेन अर्धं फलं खादितम्। अर्धं फलम् इति प्रयोगः अपि साधुः एव। अत्र कश्चन प्रश्नः अस्ति, अंशसामान्यवाची इति शब्दस्य अर्थः कः इति। यथा पूर्वमेव विवृतं, यदा फलस्य साक्षात् अर्थभागः भवति तदा यथा पूर्वम् उक्तम् अर्धम् इति, नाम भागद्वयमपि समानं भवति चेत् एव। आङ्ग्लभाषायां यत् ईक्वल् इति उच्यते तादृशं भागद्वयमस्ति चेत् अर्धम् इति।
अन्यथा अर्धः इति। तदेव समांशवाची इति उक्तं। सम अंश equal parts इति तस्य अर्थः। यदि equal parts न भवन्ति, किञ्चित् न्यूनता भवति चेत् अंशसामान्यवाची इति तस्य अर्थः। एकत्र समः अंशः, अन्यत्र अंशसामान्यम् अनईक्वल इति अर्थः। कुमारशङ्करमहोदयस्य अवगमनं जातम् इति चिन्तयामः। तेन अर्धं फलं खादितम्। अर्धं फलम् इति प्रयोगः अपि साधुः एव। अर्धं फलम् इति प्रयोगः असाधुः स्यात् इति कश्चन भ्रमः भवितुम् अर्हति। तत्र कारणं तु अर्धशब्दः एकदेशवाची। अर्थः अर्धं वा कश्चन भागः एव। एकदेशवाची अवयविना सह अभेदेन सम्बन्धं न अर्हति। अवयव अवयविनोः अभेदसम्बन्धः न भवति। पूर्वमेव दृष्टम् अर्धं फलस्य इत्यादि प्रयोगाः दृष्टाः। अर्धं फलम् इत्यत्र अर्धशब्दः विशेषणत्वेन प्रयुक्तः नास्ति। फलम् इति शब्दः अवयवी, अर्धशब्दः अवयवः। अतः तेषाम् अभेदः भवितुं नार्हति। अर्धं फलम् इति अतः प्रयोगः असाधुः इति सर्वथा न चिन्तनीयम्। अर्धं च सा पिप्पली च अर्धपिप्पली इति महाभाष्यकारेण एव उक्तम्। समानाधिकरणं समासो भविष्यति। महाभाष्ये एवं प्रयोगः अस्ति भाष्यकारस्य। समानाधिकरण्यं समासो भविष्यति। अर्धं च सा पिप्पली च अर्धपिप्पली इति एतत् परवल्लिङ्गं द्वन्द्वतत्पुरुषयोः इति सूत्रे। अत्र अर्धपिप्पल्योः समानाधिकरण्येन प्रयोगः स्फुटः। अर्धं पिप्पली इति भाष्यस्यैव प्रयोगः इत्यतः एतादृशः प्रयोगः साधुः वा इति प्रश्नः एव नास्ति। किन्तु अन्यः प्रश्नः स्यात्, अवयव अवयवीभावः अस्ति, अर्धं फलम् इत्यत्र कथं तर्हि अभेदसम्बन्धः? तदा भाष्यव्याख्याने कैयटः लिखति, अवयवे समुदाय उपचारात् समानाधिकरण्यम् इति। अतः अर्धं फलम् इति प्रयोगः अपि साधुः एव। सभायाम् अर्धजनानां व्यवहारः अशोभनः आसीत्। जनानाम् अर्धस्य इति प्रयोगः करणीयः। अर्धं नपुंसकम् इति समासविधायकं सूत्रम्। तत्र
एकाधिकरणे इति पदं पूर्वसूत्रात् अनुवर्तते। तस्मात् अवयवी एकत्वसंख्याविशिष्टः चेदेव अयं समासः। जनानामित्यत्र बहुत्वं स्फुटम्, अतः प्रथमातत्पुरुषस्य प्राप्तिः न भवति। यदि षष्ठी तत्पुरुषः इष्यते तर्हि जनार्थस्य, जनानाम् अर्थस्य इति प्रयोगः भवितुम् अर्हति। अतः जनानाम् अर्धस्य इति प्रयोगः करणीयः। अत्र अर्धफलानि सन्ति। पूर्वं यथा उक्तं फलानामर्थानि इति वाक्यं विग्रहवाक्यं यदि कथयामः तर्हि अर्धफलानि इति प्रयोगः असाधुः एव। तथा तु फलानाम् अर्थानि इति व्यस्तः एव प्रयोगः। तथापि अर्धफलानि इति सर्वथा समर्थयितुं न शक्यते इति न। अर्धं फलस्य अर्धफलम्, अर्धफलं च अर्धफलं च अर्धफलं च अर्धफलानि इति खण्डसमुच्चयः। एवं समर्थनं सिद्धान्तकौमुद्याः तत्त्वबोधिनी टीकायामेव कृतम्। एतावता उक्तेषु विषयेषु कस्यापि सन्देहः अस्ति चेत् प्रष्टुमर्हन्ति, अन्यथा अग्रे गच्छामः। अग्रिमः शब्दः अस्वस्थः सः ओषधिं सेवितवान्। ओषधिम् इति स्थाने औषधम् इति प्रयोक्तव्यम्। ओषधिः अन्यः, औषधम् अन्यत्। तयोः न समानार्थकता। ओषधयः व्रीह्यादयः भवन्ति। ओषध्यफलपाकान्ताः इति अमरकोशः। ओषधयः पेयाः न। ओषधेरजातो इति सूत्रेण अण् प्रत्यये औषधम् इति रूपम्, तत्तु पानयोग्यम्। सिद्धान्तकौमुद्यामपि ओषधेरजातो इति सूत्रे वृत्तौ औषधं पिबति इति उदाहृत्य ओषधयः क्षेत्रे रूढाः इति उक्तम्। तस्मात् सिद्धं यत् पानयोग्यम् औषधं क्षेत्रेषु वर्धमानः ओषधिः इति भेदः स्फुटः। औषधं नपुंसके, ओषधिः पुंसि।
शब्दखण्डः एतस्मिन् वर्षे पठ्यविषयः आसीत्। अत्र पठ्यम् इति अपशब्दः, पाठ्यम् इति प्रयोक्तव्यम्। पठधातुः हलन्तः, तस्मात् रुहलोर्ण्यत् इति सूत्रेण ण्यत् ण्यत् प्रत्यये आदिवृद्धिः पाठ्यम् इति रूपम्। ण्यत् प्रत्यये पठ्यम् इति रूपं कथञ्चिदपि न भवति। यत् प्रत्यये कृते तु स्यात्, किन्तु यत् प्रत्ययः अजन्तात् विहितः। अयं धातुः अजन्तः न। अजन्तः न इत्यतः यत् प्रत्ययः न भवति, तस्मात् पठ्यम् इति अपशब्दः एव। छात्रैः यत् पठ्यते तत् पठ्यपुस्तकम्, अध्यापकैः यत् पठ्यते तत् पाठ्यपुस्तकम् इति चिन्तनम् अपि असाधु एव। संस्कृतस्य विकासः पन्थाह्वानरूपेण तिष्ठति। पन्थाह्वानम् इति अपशब्दः। स्पर्धाह्वानमिति शब्दान्तरं वा प्रयोक्तव्यम्। वस्तुतः वाक्यान्तरेणैव अभिप्रायस्य अस्य आविष्करणं वरम्। पथिमार्गे आह्वानमिति विग्रहे तु पथ्याह्वानम् इति स्यात्, न तु पन्थाह्वानम् इति। अकारान्तः पन्थशब्दः संस्कृते नास्ति। नकारान्तस्य पथिन् शब्दस्य प्रथमा एकवचनान्तं रूपं पन्थाः इति। अतः स्पर्धाह्वानम् इति प्रयोगः वरम्। यदि शब्दात् तस्मात् शब्दात् न सन्तोषः तर्हि शब्दान्तरं प्रयुज्यताम्। पन्थाह्वानमिति अपशब्दः एव। कार्यकर्तारः एव एतस्य कार्यस्य आशाज्योतिषः सन्ति। आशाज्योतिषः इति अस्थाने। आशाज्योतिंषि इति प्रयोक्तव्यम्। शब्दान्तरं वा। ज्योतिष्शब्दः सकारान्तः नपुंसकलिङ्गः च। आशायाः ज्योतिंषि आशाज्योतिंषि। षष्ठी तत्पुरुषसमासः अयम्। तत्पुरुषे उत्तरपदप्राधान्यम्। उत्तरपदस्य यद् लिङ्गं तदेव लिङ्गं समस्तपदस्यापि। अतः आशाज्योतिंषि इति रूपम्। आशाज्योतिः येषां ते इति विग्रहे आशाज्योतिषः इति रूपं स्यात्, किन्तु सः अर्थः अत्र
न विवक्षितः। ऐषमे वर्षे महाकार्यक्रमः करिष्यते अस्माभिः। ऐषमे वर्षे इति असाधुः प्रयोगः। ऐषमः वर्षे इति प्रयोक्तव्यम्। वर्तमानं वर्षम् उच्यते ऐषमः इति। इदम इष समसरण प्रत्ययश्च संवत्सरे इति वार्तिकेन। तच्च वार्तिकं सद्यः परुत्परार्यैषम इति पाणिनीयस्य सूत्रस्य अनन्तरं दृश्यते। समसन् प्रत्ययः भवति इदं शब्दात्, तदा ऐषमः इति रूपम्। समसन् प्रत्ययान्तम् एतद् अव्ययम्। अतः सप्तमी इत्यादिषु विभक्तिषु रूपभेदः नास्ति। ऐषमशब्दः विसर्गयुक्तः इत्यतः अकारान्तः इति भ्रमं जनयति। तस्मात् ऐषमे वर्षे इति प्रयोगः कदाचित् क्रियेत, तदा तु अव्ययत्वात् तादृशः प्रयोगः दुष्यति। ऐषमः इत्यत्र मूर्धन्यषकारः न तु तालव्यः इत्यपि स्मर्तव्यम्। अतः ऐषमः इति रूपमपि न। परेद्युः तेन नगरं प्रति गतम्। परेद्युः इति अप्रशस्तम्। परेद्यवि इति प्रयोक्तव्यम्। परस्मिन् अहनि इति अर्थे परस्मादेत्यव्यहनि इति वार्तिकेन परशब्दात् एद्यवि प्रत्यये परेद्यवि इति रूपम्। एतदपि अव्ययम्। अन्येद्युः, पूर्वेद्युः, उभयेद्युः इत्यादिषु एद्युस् प्रत्ययः दृश्यते। अतः परेद्युः इत्यत्रापि एद्युस् प्रत्ययः इति भ्रमः बहूनां भवति। किन्तु परशब्दात् एद्युस् न विहितः, अपि तु एद्यवि प्रत्ययः विहितः। तस्मात् परेद्यवि इति रूपम्। अमुकः पुरतः इत्यादिवत् परेद्युः इति अव्युत्पन्नः वृषोदराधिवा साधुः इति वदन्ति केचन। परेद्युः इति मुग्धबोधव्याकरणात् साधु इति वदति शब्दकल्पद्रुमः।
वाणिज्ये महत् नष्टं प्राप्य सः खिन्नः। नष्टम् इति शब्दः अस्थाने, हानिः, हानिशब्दः प्रयोक्तव्यः। नष्टं नाम अदृश्यतां गतम्। प्रकृतवाक्ये अदृश्यतां गतस्य कस्यचित् पदार्थविशेषस्य प्रस्तावः कृतः। प्रस्तावः न कृतः। लाभस्य विरुद्धं पदम् अत्र इष्यते, तच्च हानिः इति पदम्। तस्मात् हानिशब्दस्य प्रयोगः एव उचितः। जातिपन्थभेदाः न भवेयुः। पन्थ इति अपशब्दः। उपासनापद्धतिः इति अथवा पदान्तरं वा प्रयोक्तव्यम्। समाजे पद्धतयः सन्ति बहवः। तत्कारणतः वैषम्यम् अपि दृश्यते। तत् वैषम्यं न भवेत् समाजे इति वक्त्रा वक्तुमिष्यते। प्रादेशिकभाषासु पान्थ इति शब्दाः उपयुज्यन्ते। संस्कृते तादृशं पदं नास्ति। अतः उपासनापद्धतिः इति वा अथवा अन्यत् किमपि पदं वा प्रयोक्तव्यम्। स च कश्चन प्रामाणिकः पुरुषः। प्रामाणिकः इति प्रयोगः अस्थाने। ऋजुः, निष्कपटः इत्यादयः शब्दाः प्रयोक्तव्याः। पदान्तरं वा प्रयोक्तव्यम्। प्रमाणेन निर्वृत्तः प्रामाणिकः। प्रमाणसिद्धः, यथार्थकारणीभूतः, यथार्थ अनुभवकारणीभूतः इत्यादयः अर्थाः। पूर्वोक्ते वाक्ये तु निष्कपटः, विश्वासार्हः, ऋजुत्वोपेतः इत्यादयः अर्थाः विवक्षिताः। तदर्थं ऋजुः, निष्कपटः इत्यादयः शब्दाः प्रयोक्तव्याः। यः निष्कपटः भवति तमेव प्रमाणत्वेन स्वीकरोति लोकः। तस्मात् निष्कपटः प्रामाणिकः भवति। एवं प्रामाणिकपदस्य परम्परया निष्कपटः इत्यपि अर्थः वक्तुं शक्यः। तथापि प्रामाणिकपदं निष्कपटार्थमात्रमेव बोधयति इति न। तस्मात् निष्कपटार्थे प्रामाणिकपदस्य प्रयोगः मा भवतु इति उच्यते। प्रान्तीयभाषाः सर्वाः संस्कृतेनैव पोषिताः। प्रादेशिकभाषाः इति प्रयोगः औचित्यम् आवहति। प्रकृष्टः अन्तः प्रान्तः इति उच्यते। अतः प्रान्तः नाम सीमा इति
अर्थः। तस्मात् प्रान्तीयभाषा इत्यस्य राज्यस्य सीमाप्रदेशेषु या भाषा भवेत् सा इति अर्थः सिद्धः भवति। स च अर्थः अत्र न विवक्षितः। विशाले प्रदेशे राज्ये याः भवन्ति ताः इति अर्थः विवक्षितः। तस्मात् प्रादेशिकभाषाः इति प्रयोगः उचितः। चारुदेवशास्त्रिणः अपि वाग्व्यवहारादर्शग्रन्थे एतम् आशयम् असकृत् प्रकटितवन्तः दृश्यन्ते। एतावत्पर्यन्तं ये अंशाः उक्ताः तत्र कस्यापि प्रश्नः अस्ति चेत् कृपया प्रष्टुमर्हन्ति। अन्यथा अन्यानि कतिचन पदानि पश्यामः। बालकाः अङ्गणे क्रीडन्ति। अङ्गणे इति नत्वोपेतं रूपं प्रयोग अनर्हं न। अङ्गणम् इत्यत्र गत्यर्थकः अगिधातुः अधिकरणे जुट् प्रत्ययः करणाधिकरणयोश्च इति सूत्रेण। अतः णत्वं न भवति इति केचन वदन्ति। किन्तु नत्वोपेतं रूपं सर्वथा असाधु न। अमरकोशस्य सुधाव्याख्याने उच्यते अङ्गणम् इति पाठे तु कुशोदरादिः इति। तत्रैव टिप्पण्यां कुशोदरादिगणे तस्य प्रवेशं निराकृतवतां वादं खण्डयित्वा सोदाहरणं प्रतिपादितं यत् अङ्गणशब्दः कुशोदरादिगणे प्रवेशम् अर्हति इति। अतः नत्वोपेतं रूपम् अपि साधु एव। फाल्गुणमासे महाशिवरात्रिपर्व भवति। फाल्गुणमासे इति अपशब्दः फाल्गुन इति प्रयोक्तव्यम्। फाल्गुनः इति तत्र निष्पत्त्यर्थकः फलधातुः उनन् प्रत्ययः गुप्च स्वार्थे अण्। नत्वं प्रति रेफषकारौ निमित्तभूतौ निमित्तस्यैव अभावात् न नत्वम्। क्वचिदुक्तिः श्रूयते गगने फाल्गुने फेने नत्वम् इच्छन्ति बर्बराः इति। बर्बराः नाम पामराः नीचाः इति। तस्मात् फाल्गुनः इत्यत्र णत्वं नास्ति। इतोपि बहवः शब्दाः अस्माभिः सुबन्तेषु द्रष्टव्याः सन्ति। अद्यतनं पाठम् अत्र समापयामः।
यदि केऽपि प्रश्नाः सन्ति तर्हि यथा भवन्तः जानन्ति एव अत्र भवन्तः प्रश्नान् प्रेषयितुमर्हन्ति। पूर्वतनपाठाः सर्वे अत्र उपलब्धाः, सर्वेपि लभ्यन्ते एव। एतं पाठम् अत्र उपसंहरामः। धन्यवादः।